नमो नमः। मम नाम मृण्मयी। अधुना वयं पर्वतीं पश्यामः। पर्वती महाराष्ट्रस्य पुणेनगरस्य दक्षिणपूर्वदिशि स्थिता अस्ति। अत्र 100+ सोपानानि सन्ति। पेश्वेकाले एतैः गजाः अपि शिखरं प्रति गच्छन्ति स्म। पर्वत्याः शिखरं समुद्रतलतः 21 सहस्राणि फीट् ऊर्ध्वं वर्तते। इतः पुणेनगरम् अतीव सुन्दरं दृश्यते। पर्वत्यां विष्णु, विठ्ठल, कार्तिकेय इत्यादीनां देवानाम् अपि मन्दिराणि सन्ति। मराठासाम्राज्यस्य प्रधानमन्त्री नानासाहेब पेश्वे महोदयः 1749 ख्रीस्ताब्दे वर्षे देवदेवेश्वरमन्दिरस्य स्थापनां कृतवान्। देवदेवेश्वरमन्दिरं पञ्चायतनमन्दिरमस्ति। मुख्यमन्दिरं शिवस्य। मुख्यमन्दिरं परितः चतुर्कोणेषु सूर्यदेव, अम्बाबाई, गणेश, विष्णु इत्यादीनां देवानां मन्दिराणि सन्ति। एषः भूमार्गः शनिवारवाडातः पर्वतीपर्यन्तं वर्तते इति श्रूयते। पानिपतस्य युद्धानन्तरं शोकाकुलः नानासाहेब महोदयः 1761 वर्षे ख्रीस्ताब्दे अत्र एव होमशालायां दिवङ्गतः जातः। एतत् तस्य समाधिस्थानं वर्तते। पर्वत्यां पेश्वे-सङ्ग्रहालयः अपि वर्तते। अत्र पेश्वे-परिवारस्य प्रासादात् प्राप्तानां वस्तूनां सञ्चयः अस्ति। आशां करोमि मम लघुचलच्चित्रं सर्वेभ्यः रोचते। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत् इति प्रार्थनां कृत्वा अहमत्र विरमामि। पुनर्मिलामः। धन्यवादः।